नमन्यवतो तैषवे नमः नमस्तेऽस्तु धन्वने बाहुभ्यामुदिते नमः यात यशस्वतमा शुभं भवते नमः शिवाशरवयायातमतयानर्द्रमणयायाते रुद्रशवातनोरघोरापापकाशिनीं तया नस्तनुवाशं तमया गिरिशं तपजागशीः यामिषं गिरिशं हस्ते एवैवरसस्तवे शिवां गिरित्रतां गुरुमायुगुंसेः पुरुषं जगतो शिवेन वदसात्वा गिरिशाच्छावधामसि यथा न सर्वमिज्यक्ष्मगुं सुमना असतो अध्यवोचितवक्ताभमो दैव्यवशिको अहिकुच्च सर्वा अंशं भयन् सर्वा आचयादधान्यः असौ यस्ताम्र अर्णवतिबभ्रसमङ्गलः येषमागमरुद्रापितवदक्षो सिता सहस्रशो वैशाखं हेड यमहे सव्यो वसर्पतनीलघ्रीव विलोहितः उतैनं गोपादृशन्दहार्यः उतैनं विश्वाभूतानि सादृक्षाम्रयात्रः नमोऽस्तु नीलघ्रीवाय सहस्राक्षाय मीडुषे आधो ये यस्य सत्त्वानोऽहं तेभ्यो करं नमः प्रमुञ्चधन्वनस्मभयोरात्मयोज्झां याश्च तेजस्तविषवपरातभगवप अवदत्तिनस्वकं सहस्राक्षिते शुधे निशीर्यशल्यानामुकाशुभो न स्मरा भव युज्यं धनकपर्धिनो विषल्लोभानवाकुम्भताम् अनेशं न शेषवा भुनशृशृङ्गदेहे याते हेतरमेरुषभहस्ते